श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। अथ प्रथमोऽध्यायः। अर्जुन विषादयोगः। अर्जुन विषादयोगः। धृतराष्ट्र उवाच। धृतराष्ट्र उवाच। धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। समवेतायुयुत्सवः। मामका पाण्डवाश्चैव मामका पाण्डवाश्चैव किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। सञ्जय उवाच। सञ्जय उवाच। दृष्ट्वा तु पाण्डवानीकम् दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य आचार्यमुपसंगम्य राजा वचनमब्रवीत्। राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूम् आचार्यमहतीं च मूम् व्यूढां द्रुपदपुत्रेण व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। तव शिष्येन धीमता। अत्र शूरा महेश्वासा अत्र शूरा महेश्वासा भीमार्जुनसमायुधि भीमार्जुनसमायुधि युयुधानो विराटश्च युयुधानो विराटश्च द्रुपदश्च महारथः। द्रुपदश्च महारथः। दृष्टकेतुश्चेकितानः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् काशीराजश्च वीर्यवान् पुरुजेत् कुन्तिभोजश्च पुरुजेत् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। सर्व एव महारथाः। अस्माकं तु विशिष्टाये अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम। तान् निबोध द्विजोत्तम। नायका मम सैन्यस्य नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। संज्ञातं तान् ब्रवीमि ते।
भवान् भीष्मश्च कर्णश्च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकम् अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषां पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु अयनेषु च सर्वेषु यथा भागमवस्थिताः यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तो भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि भवन्तः सर्व एव हि तस्य संजनयन् हर्षम् तस्य संजनयन् हर्षम् कुरु वृद्धपितामहः कुरु वृद्धपितामहः सिंहनादं विनद्यौच्चैः सिंहनादं विनद्यौचैः शङ्खं दद्मौ प्रतापवान् शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च ततः शङ्काश्च भैर्यश्च पणवानकघोमुखाः पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् सशब्दस्तु मूलोऽभवत् ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ माधव पाण्डवश्चैव माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खम् पौण्ड्रं दद्मौ महाशङ्खम् भीमकर्मावृकोदरः भीमकर्मावृकोदरः अनन्तविजयं राजा अनन्तविजयं राजा कुन्ती
कुन्तिपुत्रो युधिष्ठिरः कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च नकुलसहदेवश्च सुघोषमणिपुष्पकौ सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः शिखण्डी च महारथः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः सौभद्रश्च महाबाहुः शङ्खान् दद्मः पृथक् पृथक् शङ्कान् दद्मो पृथक् पृथक् सघोषोदार्तराष्ट्राणाम् सघोषोदात्तराष्ट्राणाम् हृदयानि व्यदारयत् हृदयानि व्यदारयत् नभश्च पृथिवीं चैव नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाह महीपते इदमाह महीपते अर्जुन उवाच अर्जुन उवाच सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहम् यावदेतान्निरीक्षेऽहम् योद्धुकामानवस्थितान् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम् योत्स्यमानानवेक्षेऽहम् ययेतेऽत्र समागताः ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः युद्धे प्रियचिकीर्षवः सञ्जय उवाच सञ्जय उवाच एवमुक्तो ऋषिकेशः एवमुक्तो ऋषिकेशः गुडाकेशेन भारत गुडाकेशेन भारत
सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः तत्रापश्यस्थितान् पार्थः पितॄनत पितामहान् पितॄनत पितामहान् आचार्यान् मातुलान् भ्रातॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा पुत्रान् पौत्रान् सखींस्तथा स्वशुरान् सुहृदश्चैव श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः कृपया परयाविष्टः विषीदन्निदमब्रवीत् विषीदन्निदमब्रवीत् अर्जुन उवाच अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि मुखं च परिशुष्यति मुखं च परिशुष्यति वेपतुश्च शरीरे मे वेपतुश्च शरीरे मे रोमहर्षश्च जायते रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुम् न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः भ्रमतीव च मे मनः निमित्तानि च पश्यामि निमित्तानि च पश्यामि विपरीतानि केशव विपरीतानि केशव न च श्रेयोऽनुपश्यामि न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा
येषामर्थे काङ्क्षितन्नः येषामर्थे काङ्क्षितन्नः राज्यं भोगसुखानि च राज्यं भोगसुखानि च तयिमेव स्थिता युद्धे तयिमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च प्राणां त्यक्त्वा धनानि च आचार्या पितरः पुत्राः आचार्या पितरपुत्राः तथैव च पितामहाः तथैव च पितामहाः मातुला श्वशुरा पौत्राः मातुला श्वशुरा पौत्राः शाला सम्बन्धिनस्तथा शाला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि एतान् हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते हेतो किं नु मही कृते निहत्यदार्तराष्ट्रान्नः निहत्य दार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् स्वबान्धवान् दातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा सुखिनः श्याम माधव सुखिनः श्याम माधव यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः लोभोपहत चेतसः कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् मित्रद्रोहे च पातकम् मित्रद्रोगे च पातकम् कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् पापादस्मान्निवर्तितुम् कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषम् प्रपश्यद्भिर्जनार्दन प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ते कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वार्ष्णेय
स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः जायते वर्णसङ्करः सङ्करो नरकायैव सङ्करो नरकायैव कुलज्ञानां कुलस्य च कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः लुप्तपिण्डोदकक्रियाः दोषैरेतैकुलज्ञानां दोषैरेतैकुलज्ञानां वर्णसङ्करकारकैः वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन मनुष्याणां जनार्दन नरके नियतं वासः नरके नियतं वासः भवतीत्यनुशुश्रुम भवतीत्यनुशुश्रुम अहो बत महत्पापम् अहो बत महत्पापम् कर्तुं व्यवसिता वयम् कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः दार्तराष्ट्रारणे हन्युः दातराष्ट्रारणे अन्युः तन्मे क्षेमतरं भवेत् तन्मे क्षेमतरं भवेत् सञ्जय उवाच सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थमुपाविशत् रथोपस्थमुपाविशत् विसृज्य सशरं चापम् विसृज्य शशरं चापम् शोकसंविघ्नमानसः शोकसंविघ्नमानसः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम अर्जुनविषादयोगो नाम प्रथमोऽध्यायः प्रथमो